ओम नमो भगवते वासुदेवाय। अथ द्वाविंशतितमोऽध्यायः। मैत्रेय उवाच। एवमाविष्कृताशेषगुणकर्मोदयो मुनिं सव्रीड इव तं सम्राडुपारतमुवाचः। मनुरुवाच, ब्रह्मासृजत स्वमुखतो युष्मानात्मपरीप्सया छन्दोमयस्तपो विद्यायोगयुक्तानलं पडान् तत्रानायासृजच्चास्मान्दोसहस्रात्सहस्रपात् हृदयं तस्य हि ब्रह्म क्षत्रमङ्गं प्रचक्षते। अतो ह्यन्योन्यमात्मानं ब्रह्म क्षत्रं च रक्षतः। रक्षति स्माव्ययो देवः स यः सदसदात्मकः। तव सन्दर्शनादेव छिन्ना मे सर्वसंशयाः। यत्स्वयं भगवान् प्रीत्या धर्ममाह रिरक्षिषोः। दिष्ट्या मे भगवान् दृष्टो दुर्दर्शो यो अकृदात्मनां। दिष्ट्या पादरजस्पृष्टं शीर्ष्णा मे भवतः शिवम्। दिष्ट्या त्वयानुशिष्टोऽहं कृतश्चानुग्रहो महान्। अपावृतैः कर्णरन्ध्रैर्जुष्टा दिष्ट्योशतिर्गिरः। स भवान् दुहितृस्नेहपरिक्लिष्टात्मनो मम। श्रोतुमर्हसि दीनस्य श्रावितं कृपया मुने। प्रियव्रतोत्तानपदोः सुसेयं दुहिता मम। अन्विच्छति पतिं युक्तं वयःशीलगुणादिभिः। यदा तु भवतः शीलश्रुतरूपवयोगुणान् अशृणोन्नारदादेश त्वय्यासीत् कृतनिश्चया। तत्प्रतीच्छ द्विजाग्र्ये मां श्रद्धयोपहृतां मया। सर्वात्मनानुरूपां ते गृहमेधिषु कर्मसु। उद्यतस्य हि कामस्य प्रतिवादो न शस्यते। अभिनिर्मुक्तसङ्गस्य कामरक्तस्य किं पुनः। य उद्यतमनादृत्या कीनाशमभियाचते क्षीयते तद्यशस्फीतं मनश्चावज्ञया हत। अहं त्वाशृणवं विद्वन् विवाहार्थं समुद्यतम्। अतस्त्वम् उपकुर्वाणः प्रत्तां प्रतिगृहाण मे। ऋषिरुवाच, बाढमुद्वोढुकामोऽहम् अप्रत्ता च तवात्मज। आवयोरनुरूपोऽसावाद्यो वैवाहिको विधि। कामस्स भूयान्नरदेवते स्याः पुत्र्या समां नायविधौ प्रतीतः। क एव ते तनयां नाद्रियेत स्वयैव कान्द्या क्षिपतीमिव श्रियम्। यां हर्म्यपृष्ठे कुणदङ्घ्रिशोभां विक्रीडतीं कन्दुकविह्वलाक्षीं। विश्वावसुर्न्यपतत्स्वाद्विमानात् विलोक्य सम्मोहविमूढचेताः। तां प्रार्थयन्तीं ललनाललामम् असैविधश्रीचरणैरदृष्टां। वत्सां मनोरुच्छपदः सुसारं को नानुमन्येत बुधोऽभियाताम्। अतो भजिष्ये समयेन साध्वीं यावत्तेजो बिभ्रयादात्मनो मे। अतो धर्मान् पारमहंस्य मुख्यान् शुक्लप्रोक्तान् बहुमन्ये अविहिंस्रान्। यतो भवद्विश्वमिदं विचित्रं संस्थास्यते यत्र च वावतिष्ठते। प्रजापतीनां पतिरेष मह्यं परं प्रमाणं भगवानन्तः। मैत्रेय उवाच, स उग्रधन्वन्यदेवाबभाषे आसीच्च तूष्णीमरविन्दनाभं। धियोपगृह्णन् स्मितशोभितेन मुखेन चेतो लुलुभे देवहूत्याः। सोऽनुज्ञात्वा व्यवसितं महिष्या दुहितुस्फुटं तस्मै गुणगणाढ्याया ददौ तुल्यां प्रहर्षितः। शतरूपा महाराज्ञी पारिबर्हान् महाधनान् दम्पत्योः पर्यदात् प्रीत्या भूषावासः परिच्छदन्। प्रत्तां दुहितरं सम्राट् सदृक्षाय गतव्यथ। उपगुह्य च बाहुभ्यामुत्कण्ठ्योन्मथिताशया अशक्नुवंस्तद्विरहं मुञ्जन् बाष्पकलां मुहुः। आसिञ्जदम्बवत्सेति नेत्रोदयर्दुहितुःशिखाः। आमन्त्र्यतं मुनिवरम् अनुज्ञातः सहानुगः। प्रतस्थे रथमारुह्य सभार्य सुपुरं नृप। उभयोर्ऋषिकुल्याया सरस्वत्या सुरोधसोः ऋषीणाम् उपशान्तानां पश्यन्नाश्रमसम्पदः। तमायान्तमभिप्रेत्य ब्रह्मावर्तात् प्रजापतिम्। गीतसंस्तुतिवादित्रैः प्रत्युदीयुः प्रहर्षिता। बर्हिष्मती नाम पुरी सर्वसम्बत्समन्विता।
न्यपदन्यत्र रोमाणि यज्ञस्य अंगं विधुन्वतः कुशा काशास्त एवासन शश्वद्हरितवर्चसः ऋषयो यैः पराभाव्य यज्ञघ्नान् यज्ञमीजिरे कुशकाशमयं बर्हिः आस्तीर्य भगवान् मनुः अयजत् यज्ञपुरुषं लब्धास्थानं यतो भुवम् बर्हिष्मतीं नाम विभुः यां निर्विश्य समावसत् तस्यां प्रविष्टो भवनं तावत्त्रय विनाशनम् सभार्यः सप्रजः कामान् बुभुजेऽन्या विरोधतः संगीयमान सत्कीर्तिः सस्त्रीभिः सुरगायकैः प्रत्यूषेषु अनुबद्धेन हृदा शृण्वन् हरेः कथाः निष्णातं योगमायासु मुनिं स्वायम्भुवं मनुं यदा भ्रंशयितुं भोगा नशेकुर्भगवत्परम् अयातयामास्तस्यासन् यामाः स्वान्दरयापनाः शृण्वतो ध्यायतो विष्णोः कुर्वतो ब्रुवतः कथाः स एवं स्वान्दरं निन्ये युगानामेकसप्ततिं वासुदेवप्रसङ्गेन परिभूतगतित्रया शारीरा मानसा दिव्या वैयासे ये च मानुषाः भौतिकाश्च कथं क्लेशा बाधन्ते हरिसंश्रयं यः पृष्टो मुनिभिप्राह धर्मान्नानाविधान् शुभान् नृणां वर्णाश्रमाणां च सर्वभूतहितः सदा एदत्त आदिराजस्य मनोश्चरितमद्भुतं वर्णितं वर्णनीयस्य तदपत्योदयं शृणु श्रीहरये नमः। इति श्रीमद्भागवते महापुराणे तृतीयस्कन्धे द्वाविंशतितमोऽध्याय सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।